शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे जन्ता च मे सत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीलञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे लक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घादित्यञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूढा च मे सुदिनञ्च मे ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतो दरिषभे नमः नमस्ते अस्त्वधम्मने बाहुभ्यामुदते नमः यातयिषुः शिवतमा शिवम् बभूवते नमः शिवा शरव्या जातवतजानो रुद्रमृडया याते रुद्रशिवा तनोरघोरापातकाशिनी तयानस्तनुभाषन्तमजा गिरिशन्ताभिजागशीः तामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् गुरुमायुगंसे पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदजक्ष्मकम् सुमना असत् अभ्यपोतदधिभक्ता प्रथमो देव्योऽभिषगे अहीरिष्ट सर्वान् ब्रह्मजन् सर्वास्तयातु धान्यः असौ यस्ताम्रो अरुणबुधबभ्रस्सु मङ्गलः ये चेमागम् रुद्रा अभितो दिक्षुश्रुताः सहस्रगो वैशागम् भेटजीमहे असौ यो वसर्पजनीलग्नेवो विरोहितः उदैनम् गोपा अदृशन्नदृशन्मुरहार्यः उदैनम् विश्वाभूतानि सदृष्टो मृडजातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे असोरे अस्य रुद्रानो हन्तेभ्यो करम् नमः त्वमुञ्च धन्वनस्तमुभयोरात्रियोर्ज्याम् यास्तते हस्तरिरवः परादा भगवो वप अवतत्यधनस्तुम् सहस्राक्षशतेषु ते निशीर्षचन्द्राणाम् मुखा शिवो नः सुमना भव विद्यम् धनस्तवर्जिनो विशल्यो बाणवागम् बुधा अनेशन्नस्येषव आहुरस्य निषङ्गचिः रातेः तन्मे वृत्तमहस्ते बभूवते धनः प्रजास्मान् विश्वतस्तमयक्ष्मजा परिभुजा नमस्ते अस्त्वायुधाजानातताय धिष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिवेधन्वनो हेतिरस्माम् वृणक्तु विश्वतः असो जयुषुभिस्तपारे अस्मम् विधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिन्द्रराजत्रिषीमदेवसीनाम् पतये नमो नमो बभ्रुषाय विन्ध्यासिनेन्नानाम् पतये नमो नमो हरिकेशाजोपवीतिने पुष्टानाम् पतये नमो नमो भवस्य वेद्यै देवताम् पतये नमो नमो रुद्राजाततारिणे क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्पदे वारिवस्कृतायौषधीनाम् पतये नमो नमः वच्चैर्घोराय क्रन्दयते पत्नीनाम् पतये नमो नमः कृत्स्नवेदाय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निर्जातिनाम् जातिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमो निषङ्गिणे चिषधिमते तस्कराणाम् पतये नमो नमो वन्धते परिवन्धते स्तादूनाम् पतये नमो नमो निषेदवे परिचराधारण्यानाम्
नमः पुष्णीषिणे गिरिचराय कुलिन्दानां पतये नमो नमः दिशुमद्दोषम्भाविभ्यश्च वो नमो नमः आतम्भानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठद्भ्यो आवद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः नमः व्याधिभ्यो विनिध्यन्तेभ्यश्च वो नमो नमः उपनाभ्यस्त्रिगंहतेभ्यश्च वो नमो नमो वृक्षेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो आज्ञाक्षुल्लकेभ्यश्च वो नमो नमो रचिभ्यो रचेभ्यश्च वो नमो नमो रचेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेभ्यश्च वो नमो नमस्तक्षभ्यो रसकारेभ्यश्च वो नमो नमः पुरालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः गिरिगद्भ्यो धम्मगद्भ्यश्च वो नमो नमः मृगद्भ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शतगन्धाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शतविष्टाय च नमो मेरुत्तमाय पेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेजसे च नमो वृद्धाय च संवृध्वने च नमो अग्रिजाय च प्रथमाय च नमः आशवेताजिराय च नमः शीघ्राय च शेभ्याय च नमः पूर्व्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सौख्याय च प्रतिसर्गाय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो मन्याय च गच्छाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुरेणाय च आशुरथाय च नमः शूराय चावभिङ्गते च नमो वर्मिणे च वरोचिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो गङ्गभ्याय च हनन्याय च नमो भिट्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे रेणुभिमते च नमस्तीक्ष्णे वेतायुधने च नमस्कायुधाय च सुधन्वने च नमस्वत्याय च वत्स्याय च नमः काट्याय च नीत्याय च नमः सोऽध्याय च सरस्याय च नमो नाट्याय च वैशम्पाय च नमः पूज्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः दीप्यजाय च दप्याय च नमो वाट्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वराय च दोरे वधाय च नमो हन्त्रे च हनेजसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च